विश्वकर्मा पूजा कर्मणोन्नतया वटुग्रहणे विनियोगः। ॐ ह्रीं श्रीं वटुकेश्वराय नमो नमः। ॐ अदसि कुसुमस्याम पदमाख्य विदवासनम् अदम्ब मालयम कृष्ण ध्यायतां नास्ति दुर्गति लाभस्तेषां भयस्तेषां कृततेषां वरालय यदामिन्दी वरोष्याम हृदयस्तु जनार्दनाः गन्धस्य महापुण्य पवित्र पवनासन आपदा हरते नित्य लक्ष्मी वसति सर्वदा। जलोबद्धो बलिराज दानवेन्द्र महाबल तेन त्वा अभिभद्राणि रक्ष्य माचराः चराः। ॐ स्वस्ति नन्द्र विहत्सव स्वस्ति न पूषा विश्ववेदाः स्वस्ति न वाक्य अरिष्टनेमि स्वस्ति नो बृहस्पतिः दधातु। ॐ विष्णु सर्वमंगलमंगल्ये वरण्यं वरदं शुभं नारायणं नमस्कृत्य सर्वकर्माणि अभिविद्यासिद्ध्यार्थं उदितोदसुरासुरे जगमानस्य विघ्नानि हन्तासु सर्वसिद्धिफलोः श्रीमान् महागणाधिपतये नमो नमः। श्रीमान् महागणाधिपतये नमो नमः। वाणी हिरण्यगर्भाय नमः। शशिपुत्राय नमः। लक्ष्मीनारायणाय नमः। उमामहेश्वराय नमः। मातृकमलेभ्यो नमः। ईश्वरदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। अविद्यादि अभ्य नमः। इन्द्रादि अभदेवाभ्य नमो नमः। राधाकृष्णाय नमो नमः। लक्ष्मी नृसिंहाय नमो नमः। एतत्कर्मं प्रधानदेवता श्रीमान् महागणाधिपतये नमो नमः। ॐ ध्याये सिंहविनायकमो दिगबाहु मध्ययुगे त्रेतायं तु मयूरवाहनमो षड्बाहुकं सिद्धिदां द्वापरे तु गदानं युगभुजा रक्तङ्गरागविभुं दुर्जे तु सिदाहङ्गरुचिरा सर्वार्थदं सर्वदा श्रीमान् महागणाधिपतये नमो नमः। ॐ गणानां त्वा गणपतिं हवामहे प्रियं त्वा प्रियपतिं हवामहे निधिरं त्वा निधिपतिं हवामहे रसोरम श्रीमान् महागणाधिपतये मावाह्यामि अत्रागच्छ। ॐ वरुणसदं वरमसि वरुणसदं सदनिर्गः वरुणसदमसि वरुणसदमासिद। ॐ भूर्भुवस्सुः वरुणाय नमः। वरुणाय मावाह्यामि अत्रागच्छ। ॐ आकृष्णावर्तमानि विजयमद्यं मद्यं च हिरण्य हिरण्मयेन सवितारथेन देवतादीव होनानि पश्यन आदित्यादिनभेभ्यो नमो नमः। आदित्यादिनभेभ्यो मावायामि अत्रागच्छ यः गच्छ यः तिष्ठ अत्राधीशां गुरुं ददारविन्दं पितारविन्द अवे हवे सूरविन्द द्वाविन्द्र इन्द्रादिगपालेभ्यो नमो नमः। इन्द्रादिगपालेभ्यो मावायामि अत्रागच्छ यः गच्छ यः तिष्ठ अत्राधीशां गुरुं अम्बे अम्बिकं बालकिरमादिकस्त्र ग्रामदेवताय नमः। ग्रामदेवताय मावायामि अत्रागच्छ यः गच्छ यः तिष्ठ अत्राधीशां गुरुं गणपत्यादिकं देवता भजन्ति। आसने आसनं समर्पयामि पादासने पादासनं समर्पयामि पद्ये पद्यं समर्पयामि धीरजं स्वाहा सिन्दूरं समर्पयामि अर्घ्यतेन अर्पयामि नासाग्रे सुगन्धितधूप। ॐ वनस्पति रसोदिय ब्रह्मार्याः दीपमज्योति ब्रह्म दीपमज्योति ॐ नाम ततो प्रार्थनाः। ॐ नायुर्देहि रसो देहि श्रियमदेहि त्वमेव च पुत्र पुत्र प्रबोधं च देहि मे गणायत वरुणस्य प्रपनशमिः जलानमधिकारक पूजयिष्याम्यहं भक्त्याः सर्वकामाः प्रसिद्धये। सूर्य। अग्निजमनयत्वा वरुणाधनाधिप शङ्कर पद्मजनिषिनन्दो मङ्गन्दो सर्वदा स्वामीश्वरी नमोऽस्तुभ्य रूपसौख्य प्रदायने स्थान काम पदे देवी सदा मंगलो हो कारिणी सदा मंगलो हो कारिणी। गणपत्यादि वन्द्यदेवताभ्यो मन्त्र पुष्पाञ्जलि समर्पणमस्तु। ॐ विघ्ने स्वराय वरदा यसुराः प्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय श्रुतिय विभोः सिदाय गौरी सुताय गणनाः नमो नमस्ते। गणपत्यादिवन्द्यदेवताभिरन्ते वेद नमस्कारं समर्पणमस्तु। ओम गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधि भव कुरुक्षेत्र गया गंगा प्रभास पुष्कराणि च। ओम विष्णु हर विष्णु हर विष्णु शुक्लांबरं धरं विष्णु शशिवर्णं चतुर्भुजापसनं वदनं ध्यायि सर्वविघ्नोपशान्तये स्मरेजव कल्याणं भारतं प्रदायते पुरुषोत्तमं वदनामि शरणं मणि संकटकरकलापाणि द्वरिका निराजित गोविन्दं पण्डरीकाख्य रक्षमां शरणागत। ओम विष्णु हर विष्णु हर विष्णु अद्यः पुण्यानिविष्ट भारत भूप्रदेशे उत्कलप्रदेशे ब्राह्मणी नदीं शाखाय कोयल नदी तीरे वेदव्यासकृतन्तराले अद्य भाद्रपद मासे शुभे शुक्ले पक्षे द्वितीयानां तिथौ एतचित्राणां नक्षत्रे वर्तमान सूर्य सिंहराशिदेवं कन्या तुन्नवसि यथास्थानवशिष्टेषु भौमादि ग्रह जोग लग्न कर्ण मुहूर्त कंसकेषु एवं विधिविजन विशिष्टायां पुण्याहं पुण्यतिथौ यजमानस्य गोत्रजे मोद्गलस्य गोत्रस्य श्रीमान् रतिगन्धनाम वीरवर्णस्य एतमनोष्टकामना पुण्यविधिर्थे एतमवा विश्वकर्मा पूजा कर्मणमुदया गुरुगणेशादि पूजन गणपत्यादि पंचदेवता पूजा अवा विश्वकर्मेण पंचदेवता पूजा तथा सति होम संकल्पहं करिष्ये हिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। ओम स्वस्ति नः स्वस्ति नो पूषा विश्ववेदाः स्वस्ति नो दाक्षिणेमि स्वस्ति नो बृहस्पतिः दधातु। घंटा बजा ओम ध्रुवासवासा मंदिरासो भगवन्ते स्वाहा हे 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 लयन्तः। ओम गंगद्वालादुलाधस्सानित्यपुष्टां गिरिषणि ईश्वरी सर्वभूतानां त्वामिहोपैरेः श्रियं सिन्धोरेव बध्यन्ते सोगना स्वादुमयः तदयं यामदस्य भाः अरुषणवादिकष्टानुधीविद्यमानः याहारदमग्नि सदाय वेदाय कामेन्द्रियाय ताहं प्रतिगृह्णामि सदनाचोरे न सोमल्यानि सुगन्धानि मालत्या देवी बहु मया हतानि। पिता त्रिभुवन पिता ब्रह्माण्ड पिता ঘরে গিয়ে দেখি কে খাইছে কিনা। ओम वाग्नेत्राय जातवेदहुतासन सुवर्णवर्णवाः आदानो विश्वतो मुखाः। ओम वैष्णवनामाय नमो नमः। ओम वैष्णवनामाय वावाह्यामि यत्र गच्छ यः गच्छ यः तिष्ठ इन्द्रं च प्राधिष्ठानं वैष्णवनामाय आसनं स्वाहा वैष्णवनामाय पादासनं स्वाहा वैष्णवनामाय मध्ये कक्षं स्वाहा शिरसे हरिहोदकं स्वाहा धूपयं स्वाहा दीपयं स्वाहा तथा विभाग अर्जुक्तो नैवेद्यं स्वाहा। ओम अग्नि वैश्वानराय विद्महे विरूपाक्षाय धीमहि तन्नो वह्निः प्रचोदयात् स्वाहा नमः। ओम भू स्वाहा भूपत्नये ओम भुव स्वाहा भुवायते ओम स्व स्वाहा ओम स्व सुते ओम भूर्भुव स्व स्वाहा ओम संगुष्टा भवतो ओम गणांतागणपतिगो हवामहे किरणंताभिर्तिगो हवामहे इन्द्रियंतादिवदिगो हवामहे वसन्नम स्वाहा इदं गणपतये ओम कर्णस्य तम्महसि वरुणतम्मसदस्सहस्रमसि स्वाहा इदं वरुणाय ओम नामस्तावर्तमानि हिरणमयसंता अधेवादिवरुणाय स्वाहा हवे हवे सोमिन्द्र स्वाहा इदं स्वाहा इदं रामदेवाय गणपत्यादिपं संतुष्टा वरदो भवाः। ओम ओम स्वाहा। आवम्मण ब्रह्मवर्षि जयतामासनारण्य प्रज्ञादि स्वाहायं ब्रह्मणि ओम भूर्भुवस्वस्वं भगवते श्रीमणि वियोयोनः प्रचोदयात् स्वाहा सावित्री ब्रह्मा सावित्री गायत्री सरस्वती सहित होमे संतुष्टा वरदो भव। ओम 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 तद विष्णु परमं पदं सदा पश्यन्ति सूरय दिव्यधुरात स्वाहा जय विष्णु नारायणाय श्री अस्ते रघुवीरत्नाः मुहूर्तत्रिपरसुनक्षत्राणि शुभमस्तुरादशेषाणं मुनिसाण सर्वलोकमैसाण स्वाहा महालक्ष्मी लक्ष्मीनारायणाय ओमे संतुष्टा वरदो भवाः। ओम उदिष्टपुरुषी किंगमे शिवहमे समुपस्थिता यदि शक्यमशकं ओम दुं दुर्गे भगवसमे स्वाहा। इदमजय दुर्गात्मं जिलामहे सुगन्धिं पुष्टिवर्धनं दुर्भागविं वज्रोक्ष्यं प्रदात स्वाहा। इदं महामृत्युञ्जयाय उमापसुतये होमे सन्तुष्टा वरदो भव। ओम तत्पुरुषाय विद्महे चन्द्रनादाय धीमहि तन्नो विश्वकर्मा प्रचोदयात् स्वाहा। विश्वकर्माय ओम तत्पुरुषाय विद्महे चन्द्रराजाय धीमहि तन्नो विश्वकर्मा प्रचोदयात् स्वाहा। विश्वकर्माय ओम तत्पुरुषाय विद्महे चन्द्रनादाय धीमहि तन्नो विश्वकर्मा प्रचोदयात् स्वाहा। इदं नमः विश्वकर्माय ओम तत्पुरुषाय विद्महे चन्द्रनादाय धीमहि तन्नो विश्वकर्मा प्रचोदयात् स्वाहा। अरे मुझे दे दे दुआ इधर इधर अपने संजय अपने इधर प्रणाम कर रहा हूं। ओम तत्पुरुषाय विद्महे चन्द्रनादाय धीमहि तन्नो विश्वकर्मा प्रचोदयात् स्वाहा। इदं विश्वकर्माय ओम तत्पुरुषाय विद्महे चन्द्रनादाय धीमहि तन्नो विश्वकर्मा प्रचोदयात् स्वाहा। इदं नमः विश्वकर्माय ओम तत्पुरुषाय विद्महे चन्द्रनादाय धीमहि तन्नो विश्वकर्मा प्रचोदयात् स्वाहा। इदं विश्वकर्माय ओम तत्पुरुषाय विद्महे चन्द्रनादाय धीमहि तन्नो विश्वकर्मा प्रचोदयात् स्वाहा। इदं नमः विश्वकर्माय ओम तत्पुरुषाय विद्महे चन्द्रनादाय धीमहि तन्नो विश्वकर्मा प्रचोदयात् स्वाहा। इदं नमः विश्वकर्माय ओम तत्पुरुषाय विद्महे चन्द्रनादाय धीमहि तन्नो विश्वकर्मा प्रचोदयात् स्वाहा। इदं नमः विश्वकर्माय ओम तत्पुरुषाय विद्महे चन्द्रनादाय धीमहि तन्नो विश्वकर्मा प्रचोदयात् स्वाहा। विश्वकर्माय ओमे सन्तुष्टा वरदो भव। ओम कृष्णाय गोविन्दाय गोविन्दाय स्वाहा। इदं नमः कृष्णाय ओम रुद्राय महाविष्णुमुख लिंगवीराभद्राभद्रमामि स्वाहा। इदं लक्ष्मीनृसिंहाय ओम रामाय रामभद्राय वेदसे माताय माताय श्रीरामचन्द्रं स्वाहा। इदं रामचन्द्राय सपरिवाराय ओम हुं हुं स्वाहा। इदं संगणमदाय ओम निरञ्जन निवासाय विद्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय नमः नमः स्वाहा। इदं चतुर्धामृते होमे सन्तुष्टा वरदो भवाः। मैं इसमें।